उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः। उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परार्थिः परमस्पष्टः तुष्टः पुष्टशुभेक्षणः। परर्थिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवपृथुः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रदुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्टिः परिग्रहः। ऋतुः सुदर्शनः कालः परमेष्टिः परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणो प्रमाणं बीजमव्ययम्। विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्टो भूद्धर्मयूपो महामकः। अनिर्विण्णस्थविष्ठो भूधर्मयूपो महामकः। नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्जो महीर्यश्च क्रतुः सत्रं सताङ्गतिः। यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः। सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनस्ववशो व्यापी नैकात्मानैककर्मकृत्। स्वापनस्ववशो व्यापी नैकात्मानैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः।